My name is Adya. I am in class 3A. My mother name is Geetu and my father name is Sanjay. ओम श्री कृष्णाय परमात्मने नमः। अथ चतुर्थोऽध्यायः ज्ञानयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्यवस्वान्मनवे प्राह मनऋक्ष्वा कवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजश्च यो विदुः सकाले नेह महत योगो नष्टः परन्तपास एवायं मया तेत्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ते तदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीय त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधून् विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् इवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुना वीतरागभयक्रोधा अन्मया मा उपाश्रिताः बहवो ज्ञानतपसा भूतामथावमागताः ये यथा मां प्रपद्यन्ते तां सतैव भजाम्यहं मम आत्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिम् अजन्त इह देवताः क्षिप्रमिमानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वरण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारम् अव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहः इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कवयो कृतमोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोधव्यं बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्यकर्मयः पश्चेत् अकर्मणि च कर्मणः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् अस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्नितर्तकर्माणं तमाहुः पण्डितं बुधाः Correct, Nana. Tyaktva is correct. Say. Tyaktva karma. त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा Tyakta. त्यक्त सर्वपरिग्रहः शारीरं केवलं कुर्वन्नाप्नोति किल्बिषम् यदृच्छालावसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निवर्त्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रलीयते ब्रह्मार्पणं ब्रह्माभिः ब्रह्माग्नौ ब्रह्मणामृतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनां दैवमेवापरे यज्ञम् योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञेनैवोपजुह्वति श्रोत्राणीनीन्द्रियानन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाणिषु जुह्वति श्रद्धादीन् सर्वाणि इन्द्रिय सर्वाणि इन्द्रियकर्माणि ज्ञानकर्माणि चापरे आत्मसंयमयोगात् न जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः अपाने
ते प्राणं प्राणे पानं तथा परे प्राणापानगतिरुत्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेप्येते यज्ञविदः यज्ञशपितकल्मषाः యజ్ఞశిష్ట यज्ञशिष्टामृतभुजाः यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञाः विदधा ब्रह्मणो मुखे कर्मजान् विदितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद् यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तत्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनः सत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डवा येन भूतान्यशेषेण रक्षस्यात्मन्यथो मयि अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्रवेणैव रुचिनं सन्तरिष्यसि अथैधांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रेयान् श्रद्धावान् लभते ज्ञानम् तत्परः स यदेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिः अचिरेणाधिगच्छति अग्नश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं कृष्टं ज्ञानात्सिनात्मनः चित्वयनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः. Okay, Nana. I will ask you a few things. Sarvani Indriya, that shloka, tell me. सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगात् न जुह्वते ज्ञानदीपिते. Good. Actually, you told Jnana Karmani, so that was the correction. And then Ajnatvana Punarmoham. Api chedasi first. Api chedasi पापेभ्यः Api chedasi papebhyah. Say again. अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्रविष्टैव रुचिनं सन्तरिष्यसि.
Santarishyasi. Sha is not audible there. Okay. Good. Very good. Here and there. This one after aparenitaharaha. That shloka, tell me. And which shloka next? Aparenitaharaha. अपरे नियताहारः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदः यज्ञशपितकल्मषाः Which shloka next? यस्य सर्वे Agnesistamrita bhujaha. Okay, that you are missing. Okay, you need hint there. Very, very good. Okay. Let's join in Google Meet.